श्रीगुरुभ्यो नमः। श्रीगणेशाय नमः। श्रीमात्रे नमः। ओं कामेश्वर प्राणनाढ्यै नमः। श्रीमद्देवी भागवत महापुराण मूलपारायणं स्कन्दं 1 अध्याயம் 12 पुरूरवन पिறப்பு. ओं नमः चण्डिकायै सूत उवाच ततः पुरुरवा यज्ञे इलायां कथयामि वः बुधपुत्रो अतिधर्मात्मा यज्ञकृद्दानतत्परः युसुद्युम्नो नाम भूपालः सत्यवादी जितेन्द्रियः सैन्धवं हयमारुह्य चचार मृगयां वने युतः कतिपयामाद्यैः दर्शितश्चारुकुण्डलः धनुराजगवं बद्ध्वा बाणसङ्गं तथाद्भुतं सभ्रमंस्तद्वनो देशे हन्यमानोरुन्मृगान् शशांच सूकरां चैव खड्गाञ्च गवयांस्तथा शारभान् महिषां चैव साम्बरान् वनकुक्कुटान् निघ्नन्मेद्यान् पशून् राजा कुमारवनमाविशत् मेरोरथस्थले दिव्यं मन्दारद्रुमराजितम् अशोकलतिकाकीर्णं बहुलैरधिवासितं शालैस्थालैस्तमालैश्च चम्पकै पनसैस्तदा आम्नैर्निभैर्मधुकैश्च माधवीमण्डपावृतं दाडिमैर्नारिकेलैश्च कदलीखण्डमण्डितं यूतिकाकालतीकुन्द पुष्पवल्ली समावृतं हंसकारण्डवाकीर्णं कीचकध्वानिनादितं भ्रमरालिरुतावरामं वनं सर्वसुखावहं दृष्ट्वा प्रमुदितो राजा सुद्युम्न सेवकैर्वृतः प्रविष्टस्तत्र राजर्षिः स्त्रीत्वमाप क्षणात् ततः अश्वोऽपि वडवा जातः चिन्ताविष्टः भूपतिः किमेतद्दिति चिन्तार्थः चिन्त्यमानः पुनः पुनः दुःखं बहुतरं प्राप्तः सुद्युम्नो लज्जयान्वितः किं करोमि कथं यामि गृहं स्त्रीभावसंयुतः कथं राज्यं करिष्यामि केन वा वञ्चितो ह्यहम् ऋषयौ ऊचुः सूताश्चर्यमिदं प्रोक्तं त्वया यल्लो महर्षणात् सुद्युम्न स्त्रीत्वमापन्नो भूपतिर्देवसन्निभिः किं तत् कारणमाचक्ष्व वने तत्र मनोहरे किं कृतं तेन राज्ञा च विस्तरं वद सुव्रत सूत उवाच एकदा गिरिशं द्रष्टुं ऋषय सनकादयः दिशो विधिमिराभासाः कुर्वन्तः समुपागमन् तस्मिन् च समये तत्र शङ्करप्रमदायुतः क्रीडासक्तो महादेवो विवस्त्राकामिनी शिवा उत्संगे संस्थिता भर्तुरममाणा मनोरमा तान् विलोक्याम्बिका देवी विवस्त्राव्रीडिता वृषं भर्तुरङ्गात् समुत्थाय वस्त्रमादाय पर्यदात् लज्जाविट्टास्थिता तत्र वेपमानातिमानिनी ऋषयोऽपि तयोर्वीक्ष्य प्रसङ्गं रममाणयोः परिवृत्य ययुस्तूर्णं नारायणाश्रमं ह्रीयुतां कामिनीं वीक्ष्य प्रोवाच भगवान् हरः कथं लज्जातुरासि त्वं सुखं ते प्रकरोम्यहम् अद्य प्रभृतियो मोहात् पुमां कोऽपि वरानने वनं च प्रविशेद्दे तत्स वै योषिद्भविष्यति इति शब्दं वनं तेन ये जानन्ति जना क्वचित् वर्जयन्तीह ते कामं वनं दोषसमृद्धिमत् सुद्युम्नस्तु तद् अज्ञानात् प्रविष्ट सचिवैः सह तथैव स्त्रीत्वमापन्नः तैः सहेति न संशयः चिन्ताविष्टस राजर्षिः न जगाम गृहं ह्रिया विचचार बहिस्तस्माद्वनदेशादितस्थितः इळेति नाम सम्प्राप्तं स्त्रीत्वेतेन महात्मना विचरंस्तत्र सम्प्राप्तो बुधसोमसुतो युवा स्त्रीभिः परिवृतां तां तु दृष्ट्वा कान्तां मनोरमां हावभावकलायुक्तां चकमे भगवान् बुधः स्थापितं चकमे कान्तं बुधं सोमसुतं पतिं संयोगस्तत्र सञ्जातः तयो प्रेम्णा परस्परं स तस्यां जनयामास पुरूरवसमात्मजम् इळायां सोमपुत्रस्तु चक्रवर्ती नमुत्तमं सा
स ददास्य तशां दृष्ट्वा सुद्युम्नस्य कृपान्वितः अतोषयन् महादेवं शङ्करं लोकशङ्करं तस्मै स भगवांस्तुष्टः प्रददौ वाञ्छितं वरं वसिष्ठप्रार्थयामास पुंस्त्वं राज्ञप्रियस्य च शङ्करस्तु निजां वाचं ऋतां कुर्वन्नुवाचः मासं पुमांस्तु भविता मासं स्त्रीभूपति किल इत्थं प्राप्य वरं राजा जगाम स्वगृहं पुनः चक्रे राज्यं स धर्मात्मा वसिष्ठस्यानुग्रहात् स्त्रीत्वे तिष्ठति हर्येषु पुंस्त्वे राज्यं प्रशास्ति च प्रजास्तस्मिन् समुद्रे जजापमन्त्रमत्यर्थं प्रेमपूरितमानसः परितुष्टा तदा देवी सगुणा तारिणी शिवा सिंहारूढा स्थिता चाग्रे दिव्यरूपा मनोरमा वारुणीपानमसम्मत्ता मदा दुघूर्णितलोचना दृष्ट्वा तां दिव्यरूपां च प्रेमाकुलितलोचनः प्रणम्य शिरसा प्रीत्या तुष्टाव जगदम्बिकाम् इलोवाच दिव्यं च ते भगवति प्रतितं स्वरूपं दृष्टं मया सकललोकहितानुरूपं वन्दे त्वदङ्घ्रिकमलं सुरसङ्गसेव्यं कामप्रदं जननीं चापि विमुक्तिदं च को वेत्ति तेऽम्बुविमर्त्य तनोर्निकामं मुह्यन्ति यत्र मुनयश्च सुराश्च सर्वे ऐश्वर्यमेतदखिलं कृपणे दयां च दृष्ट्वैव देवि सकलं किल विस्मयो मे शम्भुर्हरिकमलजो मघवारविश्च वित्तेशवन्निवरुणा भवनश्च सोमः जानन्ति नैव वसवोऽभिहिते प्रभावं पुत्येद्गतं तव गुणानगुणो मनुष्यः जानाति विष्णुरमितद्युतिरम्ब साक्षात् त्वां सात्विकीमुतद्विजां सकलार्थदां च को राजसीं हर उमां किल तामसीं त्वां वेदाम्बिकेन क्वाहं सुमन्दमतिरप्रतिमप्रभावः क्वायं तवाति निपुणो मयि सुप्रसादः जाने भवानि चरितं करुणासमेतं यत्सेवकां च दयसे त्वयि भावयुक्तान् वृत्तस्त्वया हरिरसौ वनजेशयापि नैवाचरत्यपि मुदं मधुसूदनश्च पादौ तवाति पुरुष किल पावकेन कृत्वा करोति च करेण शुभौ पवित्रौ वाञ्छत्यहो हरिरशोकविवाति कामं पादाहतिं प्रमुदितः पुरुषः पुराणः तां त्वं करोषि ऋषिता प्रणतं च पादे दृष्ट्वा पतिं सकल वक्षस्थले वससि देवी सदैव तस्य पर्यङ्कवत्सुचरिते विपुलेति शान्ते सौदामिनीव सुगने सुविभूषिते च किं तेन वाहनमसौ जगदीश्वरोऽपि त्वं सेज्जहासि मधुसूदनमम्बकोपान् नैवार्चितोऽपि स भवेत् किल शक्तिहीनः प्रत्यक्षमेव पुरुषं स्वजनस्त्यजन्ति शान्तं श्रियोज्झितमतीव गुणैर्वियुक्तं ब्रह्मादयसुरगणा न तु किं युवत्यो ये त्वत्पदाम्बुजमहर्निशामाश्रयन्ति मन्ये त्वयैव विहिता खलु ते पुमांसः किं वर्णयामि तव शक्तिमनन्त त्वं नापुमान् न च पुमानिति मे विकल्पो या काशी देवी सगुणाननु निर्गुणावात् तां त्वां नमामि सततं किल भावयुक्तो वाञ्छामि भक्तिमचलां त्वयि मातरं तु सूत उवाच इति स्तुत्वा महीपालो जगाम शरणं तदा परितुष्टा ददौ देवी तत्र सायुज्यमात्मने शुद्धिम्नस्तु ततः प्राप पदं परमकं स्थिरं तस्या देव्या प्रसादेन मुनीनामपि दुर्लभम् इति श्रीमद्देवी भागवत महापुराणे अष्टादशसाहस्र्यां संहितायां प्रथमस्कन्धे शुद्धिम्नस्तुति नाम द्वादशोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।